नमो भगवते वासुदेवाय। राजोवाच अजातशत्रोस्तं दृष्ट्वा राजसूयमहोदयं सर्वे मुमुदिरे ब्रह्मन्नृदेवाये समागताः। दुर्योधनं वर्जयित्वा राजानः सर्षयः सुराः इति श्रुतन्नो भगवंस्तत्र कारणमुच्यताम्। ऋषिरुवाच पितामहस्य ते यज्ञे राजसूये महात्मनः बान्धवाः परिचर्यायां तस्यासन् प्रेमबन्धनाः। भीमो महानसाध्यक्षो धनाध्यक्षः सुयोधनः सह देवस्तु पूजायान्नकुलो द्रव्यसाधने गुरुशुश्रूषणे जिष्णुः कृष्णः पादावने जने परिवेषणे द्रुपदजा कर्णो दाने महामनाः युयुधानो विकर्णश्च हार्दिक्यो विदुरादयः बाल्लीकपुत्रा भूर्याद्याये च सन्तर्दनादयः निरूपिता महायज्ञे नानाकर्मसु ते तदा प्रवर्तन्ते स्म राजेन्द्रराज्ञः प्रियचिकीर्षवः ऋत्विक्सदस्य बहुवित्सु सुहृत्तमेषु स्विष्टेषु सूनृतसमर्हणदक्षिणाभिः चैद्ये च सात्वतपतेश्चरणं प्रविष्टे चक्रुस्ततस्त्ववभृथस्नपनन्द्युनद्याम् मृदङ्गशङ्खपणवधुन्धुर्यानकगोमुखाः वादित्राणि विचित्राणि नेदुरावभृथोत्सवे नर्तक्यो न नृतुर्हृष्टा गायका यूथशो जगुः वीणा वेणुतलोन्नादस्तेषां सदिवमस्पृशत् चित्रध्वजपताकाग्रैर्भेन्द्रस्यन्दनार्वभिः स्वलङ्कृतैर्भटैर्भूपानिर्ययूरुक्ममालिनः यदुसृञ्जयकाम्बोजकुरुकेकयकोसलाः कम्पयन्तो भुवं सैन्यैर्यजमानपुरःसराः सदस्यर्त्विग्विजश्रेष्ठा ब्रह्मघोषेण भूयसा देवर्षिपितृगन्धर्वास्तुष्टुवुः पुष्पवर्षिणः स्वलङ्कृता नरा नार्यो गन्धस्रग्भूषणाम्बरैः विलिम्पन्त्योऽभिषिञ्चन्त्यो विजह्रुर्विविधैरसैः तैलघोरसगन्धोदहरिद्रासान्द्रकुङ्कुमैः पुंभिर्लिप्ताः प्रलिम्पन्त्यो विजह्रुर्वारयोषितः गुप्तानृभिर्निरगमन्नुपलब्धुमेतद्देव्यो यथा दिवि विमानवरैर्नृदेव्यः तामातुलेयसखिभिः परिषिच्यमानाः सव्रीडः सविकसद्वदनाभिरेजुः ता देवरानुतसखींसि शिचुर्धृतेभिः क्लिन्नाम्बरा विवृतगात्रकुचोरुमध्याः औत्सुक्यमुक्तकबराच्यवमानमाल्याः क्षोभन्दधुर्मलधियां रुचिरैर्विहारैः ससम्राड्रथमारूढः सदश्वं रुक्ममालिनं व्यरोचतः स्वपत्नीभिः क्रियाभिः क्रतुराडिव पत्नी संयाजावभृत्यैश्चरित्वा ते तमृत्विजः आचान्तं स्नापयाञ्चक्रुर्गङ्गायां सह कृष्णया देवदुन्दुभयो नेदुर्नरदुन्दुभिभिः समं मुमुचुः पुष्पवर्षाणि देवर्षिपितृमानवाः सस्नुस्तत्र ततः सर्वे वर्णाश्रमयुता नराः महापातक्यपि यतः सद्यो मुच्येत किल्बिषात् अथ राजा हते क्षौमे परिधाय स्वलङ्कृतः ऋत्विक्सदस्य विप्रादीनानर्चाभरणाम्बरैः बन्धुज्ञातिनृपान् मित्रसुहृदोऽन्यांश्च सर्वशः अभीक्ष्णं पूजयामास नारायणपरो नृपः सर्वे जनाः सुररुचो मणिकुण्डलस्रगुष्णीषकञ्चुकदुकूलमहार्घ्यहाराः नार्यश्च कुण्डलयुगालकवृन्दजुष्टवक्त्रश्रियः कनकमेखलया विरेजुः
अथर्त्विजो महाशीलाः सदस्या ब्रह्मवादिनः ब्रह्मक्षत्रियविक्षूद्रा राजानो ये समागताः देवर्षिपितृभूतानि लोकपालाः सहानुगाः पूजितास्तमनुज्ञाप्य स्वधामानि ययुर्नृप हरिदासस्य राजर्षे राजसूयमहोदयम् नैवातृप्यन् प्रशंसन्तः पिबन्मर्त्योऽमृतं यथा ततो युधिष्ठिरो राजा सुहृत्सम्बन्धि बान्धवान् प्रेम्णा निवासयामास कृष्णं च त्यागकातरः भगवानपि तत्राङ्गन्यवात्सीत् तत्प्रियङ्करः प्रस्थाप्य यदुवीरांश्च साम्बादींश्च कुशस्थलीम् इत्थं राजा धर्मसुतो मनोरथमहार्णवम् सुदुस्तरं समुत्तीर्य कृष्णेनासीद्गतज्वरः एकदान्तःपुरे तस्य वीक्ष्य दुर्योधनश्रियम् अतप्यद्राजसूयस्य महित्वं चाच्युतात्मनः यस्मिन्नरेन्द्रदितिजेन्द्रसुरेन्द्रलक्ष्मीर्नानाविभान्ति किल विश्वसृजोपक्लृप्ताः ताभिः पतीन् द्रुपदराजसुतोपतस्थे यस्यां विषक्तहृदयः पुरुराडतप्यत यस्मिंस्तदा मधुपतेर्महिषी सहस्रं श्रोणीभरेण शनकैः क्वणदङ्घ्रिशोभम् मध्ये सुचारुकुचकुङ्कुमशोणहारं श्रीमन्मुखं प्रचलकुण्डलकुन्तलाढ्यम् सभायां मयक्लृप्तायां क्वापि धर्मसुतोऽधिराट् वृतोऽनुजैर्बन्धुभिश्च कृष्णेनापि स्वचक्षुषा आसीनः काञ्चने साक्षादासने मघवानिव पारमेष्ठ्यश्रियाजुष्टस्तूयमानश्च वन्दिभिः तत्र दुर्योधनो मानीपरीतो भ्रातृभिर्नृप किरीटमालीन्यविशदसि हस्तः क्षिपन्दृशा स्थलेभ्य गृह्णाद्वस्त्रान्तञ्जलं मत्वा स्थले पतत् जले च स्थलवद्भ्रान्त्यामयमाया विमोहितः जहास भीमस्तं दृष्ट्वा स्त्रियो नृपतयो परे निवार्यमाणा अप्यङ्गराज्ञा कृष्णानुमोदिताः सव्रीडितो वाग्वदनो रुषाज्वलन् निष्क्रम्यतोष्णीं प्रययौ गजाह्वयम् हा हेति शब्दः सुमहानभूत् सतामजातशत्रुर्विमना इवाभवत् बभूव तूष्णीं भगवान् भुवोभरं समुज्जुहेर्षुर्भ्रमति स्म यदृशा एतत्तेऽभिहितं राजन् यत्पृष्टोऽहमिह त्वया सुयोधनस्य दौरात्म्यं राजसूये महाक्रतौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे दुर्योधनमानभङ्गो नाम पञ्चसप्ततितमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।